स्फिग्देशेनातिताम्रेण रराजस महाकपिः महता दारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तरगतो वायुर्जीमूत इव गर्जति खे यथा निपतन्त्युल्का ह्युत्तरान्ताद्विनिसृता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः पतत्पतङ्गसङ्कासो वायतः सुशुभे कपिः प्रवृद्ध इव मातङ्गः कक्ष्यया बध्यमानया उपरिष्टाच्छरीरेण छायया चावगाढया सागरे मारुताविष्टा नौरिवासीत्तथा कपिः यं यं देशं समुद्रस्य जगाम स महाकपिः ससतस्योरुवेगेन सोन्माद इव लक्ष्यते सागरस्योर्मिजालानामुरसा शैलवर्ष्मणाम् अभिघ्नं स्तु महावेगः पुप्लुवे स महाकपिः कपिवातत्स बलवान् मेघवातत्स निःसृतः सागरं भीमनिर्घोषं कम्पयामास तुर्भृशम् विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्भसि पुप्लुवे कपिशार्दूलो विकिरन्निव रोदसी मेरुमन्दरसङ्कासानुद्धतान् स महार्णवे अतिक्रामन् महावेगस्तरङ्गान् गणयन्निव तस्य वेगसमुद्धूतं जलं सजलदं तदा अम्बरस्थं विबभ्राज शारदाभ्रमिवाततम् तिमिनक्रजुषाः कूर्मा दृश्यन्ते विवृतास्तदा वस्त्रापकर्षणेनेव शरीराणि शरीरिणाम् प्लवमानं समीक्ष्याथ भुजङ्गाः सागरालयाः व्योम्नितं कपिशार्दूलं सुपर्ण इति मेनिरे 10 योजनविस्तीर्णा 30 योजनमायता छाया वानरसिंहस्य जले चारुतराभवत् श्वेताभ्रघनराजीव वायुपुत्रानुगामिनी तस्य सा सुशुभे छाया वितता लवणाम्भसि सुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः